चतुपदा द्विपदा चक्रपदा चंद्रा चंद्रा देवी सम्यंतवासासो महासाक्षात् आवृतः सह ब्रह्मादिकयः सप्तदेव्याः पूर्वेगां पन्थामनुदृश्यति अन्वाले भिलेर्यो नस्मिन्ना ॐ जाग्रतो दूरमुदैति दैवन्तदुस्तस्य तथैवैति दूरं गमं ज्योतिकाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु यज्ञानमुदचेतो नितिष्ठज्योतिरन्नारभितं प्रजासु दशान्तरिते जगद्गणपतिये तन्मे मनः शिवसङ्कल्पमस्तु देवेकं भूतं भुवनं भव्यपरिग्रहीतवृतेन समन्वादेन जगत्सायने सप्तहोरा तन्मे मनः शिवसङ्कल्पमस्तु तस्मिन् दृशः सामजतु भोगितस्मिन् प्रतिष्ठारधनाभाविवादाः तस्याश्रितको सर्वमोदं प्रदानात् तन्मे मनः शिवसङ्कल्पमस्तु शुभारतिरश्वानिवदन्मनुव्यायनेयदेभेषु विपादिन इव भक्तमरिरञ्जरिष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ वा सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादः सर्वोऽमिको सर्वतस्मृतमाख्यतिष्ठत्शाङ्गोदां पुरुष एवेदङ्गो सर्वाञ्जतभूताञ्च वाव्यं भूतानिरतवशेषानो जगन्नेनातिदोहति हेतापास्यमहिमातो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं देवी त्रिपादो द्व उदयपुरुषः पादोषेह पवन पुनः ततोऽप्युग्रन्व्यक्रामशासनानशने अपि ततोऽपिलाडजायत पिलाजो अधिपुरुषः स जातो अत्यर्षतपश्चात् भूमिमतो पुनः तस्माद्यज्ञा सर्वभूतः समृतं मृगदाज्यं पशोस्तां शक्रे पायव्यानारण्या ग्राम्याश्च ये तस्माद्यज्ञा सर्वभूतानि च सामानि जतिले छन्दकुसि जतिले तस्मात् स्वाजायन्नदे केतो भयानः कालो हरिक्षोक्षं गुरुभङ्गादवगतः दीनदेवाय दत्तसाध्याधिकैक्षये तत्पुरुषं ज्ञानयो कलिराजन्वयं यामुखं भक्ष्यासित्यत्वा वेदे ब्राह्मणो शूद्रो अजायत जलमानसो धातुशोभो शूद्रो अजायत स्वकारायत नभ्याः श्रीगङ्गच्छिदुं शिष्णोभ्यो हुतुलमस्तदानं प्रियाम्यमृतसहस्रतारतालोकामकर्पयन्नकृगेण हरिराधीवाग्मयमदनवदं सत्तोऽस्या श्रीराजश्री महा
Thank you.